Shri Gurubhyo Namaha Hari Om Gananam Tva Ganapatigum Havamahe Kavim Kavinam Upamashravastamam Jeshtarajam Brahmana Brahmanaspadana Shrunvannoti Bisida Sadanam Prano Devi Saraswati Vajepirvajinivati Dinamavitrayavatu Ganeshaya Namaha Saraswatyai Namaha Shri Gurubhyo Namaha Hari Om Om Namo Bhagavate Rudraya Om Namaste Rudramanyava Utota Ishave Namaha Namaste astu danvane bahubhyamutate namaha Yata ishu shivatama shivam babhuvate danuhu Shiva sharavyayata vatayano rudramridaya Yate rudra shivata nura ghora papakashini Tayanastanu vashantamaya girisham tabichakashi Yamishum girishantahaste bibarshastave Shivam giritratam kurumahigumsi purusham jagat Shivena vachasa tva girishacha vadamasi Yatana sarvamijjagadayakshmagum sumana asat Hadyavocha dadivakta pratamo devyo bishak Ahigascha sarvanjambayan sarvaschayatu danyaha Asauyastamro aruna utababrusu mangalaha Ye che magum rudra abito dikshushrita Sahasrasho vaishagum heda emahe Asauyo vasarpati nilagrivo vilohitaha Utainam gopa adrishan adrishannodaharyaha Utainam vishva bhutani sadrishto mridayatinaha Namo astu nilagrivaya sahasrakshaya midushe Atoye asya satvanoham tebhyo karannamaha Pramunchadanvanastvamubayorartniyorjam Yascha te hasta ishavav parata bhagavo vapa Havatatyadanostvagum sahasrakshashate shude Nishirya shalyanam mukashivo nasumana bhava Vidyam danukka pardino vishalyo banavagum uta Haneshanasyeshava aburasya nisham gatihi Yate hetirmi dushtamahaste babhuvate danuhu
तयास्मान विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते हस्त्वायुधाय नाथताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव दन्वने परिते दन्वनो हेतिरस्मान् वृणक्तु विश्वतः अतो य इषुदिस्तवारे हस्मन्निदेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बब्लुषाय विव्याधिने नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः ककुबाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रिकाभिभ्यो जिगागुं सद्भ्यो मुष्णतां पतये नमो नमोऽसिमद्भ्यो नक्तं चरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो दन्वादिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः
आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः स्तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविद्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यो रतपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः स्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो दन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मेदुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्ध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्बाय च नमो जगन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च
कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः शूराय च वविन्दते च नमो वर्मिने च वरूतिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमः स्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुदन्वने च नमः श्रुत्याय च पत्याय च नमः कात्याय च नेप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वत्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः स्तीर्त्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाद्याय च नमः षष्प्याय च पेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः इरिन्याय च प्रपत्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ट्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः कात्याय च गह्वरेष्टाय च नमो हृदयाय च निवेश्प्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमो पगुरमानाय च विघ्नते च नमः आकिदते च प्रकिदते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विच्चिन्वत्केभ्यो नमः आनिर्हत्तेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता
Hesham Purushanamesham Pashunam Maber Maromo Esham Kinchana Mamat Yate Rudra Shiva Tanu Shiva Vishvaha Beshaji Shiva Rudrasya Beshaji Tayano Mrida Jivase Imagum Rudraya Tavase Kapardine Kshayadviraya Prabaramahe Matim Yatanashamma Sadvipade Chatushpade Vishvam Pushtam Grame Asminnanaturam Mridano Rudrotano Mayaskridhikshayadviraya Namasa Videmate Yacham Chayoscha Manuraya Jepita Tadashyama Rudra Pranitau Mano Mahanta Mutamano Arbakam Mana Ukshanta Mutamana Ukshitam Mano Vadiv Pitaram Motamataram Priyamanastanuvo Rudraririshaha Manastoketanaye Mana Ayushimano Goshumano Ashveshuririshaha Viran Mano Rudrabhamito Vadhir Havishmanto Namasa Videmate Arate Gogna Utapurushagne Kshayadviraya Sumnamasmete Astu Rakshachano Adichadeva Bruhyadachana Sharmayachadvibaraha Stuheshrutam Gartasadam Yuvanam Mriganna Bhimamupahat Numugram Mridajaritre Rudrastavano Anyante Asmanniva Pantusena Parino Rudrasya Hetirvrinaktu Paritveshasya Durmatiragayo Avastira Magavadbyasthanushvamidvastokayatanayaya mridaya Midushtama Sumana Bhava Parame Vriksha Ayudan Nidaya Kritim Vasana Acharapinakam Bibradagahe Vikirida Vilohita Namaste Astu Bhagavaha Yaste Sahasragum Hetayonyamasmanniva Pantuta Sahasrani Sahasrada Bahuvostava Hetayaha Tasamishano Bhagavav Parachina Mukha Kridhi Sahasrani Sahasrasho Ye Rudra Adibhum Yam Teshagum Sahasrayo Jane Vadanvani Tanmasi Asmin Mahatyarnaventarikshe Bhavadi Nilagriva Shitikanta Sharvadaha Kshamachara Nilagriva Shitikanta Divagum Rudra Upashrita Ye Vriksheshu Saspinjara Nilagriva Vilohita Ye Bhutana Madipatayo Vishikasakapardinaha Ye Anneshu Vividyanti Patreshu Pibato Janan
ये पतां पतिरक्षय ऐलभृद्धाय व्युदः ये तीर्थानि प्रचरन्ति स्त्रिकावन्तो निषङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषागुंसहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृदयन्तु तेयं द्विष्मो यश्च नो द्वेष्टितं वोजम्बे ददामि त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सुय ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु ये ते सहस्रमयुतं पाशामृत्यो मर्त्याय हन्तवे तान यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि तमुष्टु हि यस्विषुः सुदन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहेसौ मनसाय रुद्रं नमोभिर्देवमसुरं दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो यगुं शिवाभिमर्शनः ॐ शान्ति शान्ति शान्तिः ॐ अग्नाविष्णु सजोषसे मा वर्धन्तु वां गिरः द्युम्नेर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च आदितं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च ओजश्च मे सहश्च आयुश्च मे जरा च आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परुगुंषि च मे शरीराणि च मे ज्येष्ठ्यं च आदिपत्यं
Satyam cha me Manyuscha me Bhamascha me Mascha me Ambascha me Jema cha me Mahima cha me Varima cha me Pratima cha me Varshma cha me Draguya cha me Vriddam cha me Vriddishcha me Satyam cha me Shraddha cha me Jagat cha me Dhanam cha me Vashascha me Tvishishcha me Krida cha me Modascha me Jatam cha me Janishyamanam cha me Suktam cha me Sukritam cha me Vittam cha me Vedyam cha me Bhutam cha me Bhavishyat cha me Sugam cha me Supatam cha Mariddam cha Mariddish cha me Kliptam cha me Kliptishcha me Matishcha me Sumatishcha me Sham cha me Mayashcha me Priyam cha me Nukamascha me Kamascha me Saumanasascha me Badram cha me Shreyascha me Vasyascha me Yashascha me Bhagashcha me Dravinam cha me Yanta cha me Dharta cha me Kshemascha me Dhritishcha me Vishvam cha me Mahascha me Sambitcha me Gnatram cha me Sushcha me Prasushcha me Siram cha me Layashcha Martam cha me Mritam cha me Yakshmam cha me Namayachcha me Jivatushcha me Dhirgayutvam cha me Namitram cha me Bhayam cha me Sugam cha me Shayanam cha me Susha cha me Sudinam cha me Urcha me Sunrita cha me Payascha me Rasascha me Gritam cha me Madhu cha me Sagdishcha me Sapitishcha me Krishishcha me Vrishtischa me Jaitram cha ma Audbidyam cha me Rayishcha me Rayashcha me Pushtam cha me Pushtishcha me Vibhucha me Prabhucha me Bahucha me Bhuyashcha me Purnam cha me Purnataram cha me Kshitishcha me Kuyavashcha me Nam cha me Kshat me Vrihayascha me Yavashcha me Mashashcha me Tilashcha me Modgashcha me Kalvashcha me Godumashcha me Masurashcha me Priyangavashcha me Navashcha me Shyamakashcha me Nivarashcha me Ashmacha me Mrittika cha me Girayascha me Parvatashcha me Sikatashcha me Vanaspatayascha me Hiranyam cha me Yascha me Sisam cha me Trapushcha me Shyamam cha me Loham cha me Gnishcha ma Apashcha me Virudashcha ma Oshadayashcha me Krishtapacham cha me Krishtapacham cha me Gram yashcha me Pashava aranyashcha Yagnena kalpantam Vittam cha me Vittishcha me Bhutam cha me Bhutishcha me Vasu cha me Vasatishcha me Karma cha me Shakti Tishcha me Rtashcha ma Hemashcha ma
इतिश्च मे गतिश्च मे अग्निश्च महेन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मेऽश्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च महेन्द्रश्च मे द्यौश्च महेन्द्रश्च मे दिशश्च महेन्द्रश्च मे मूर्धा च महेन्द्रश्च मे प्रजापतिश्च महेन्द्रश्च मे अगुंशुश्च मे रश्मिश्च मे दाभ्यश्च मे दिपतिश्च म उपागुंशुश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च म आग्रायनश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे तिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हारियोजनश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे दिष्णियाश्च मे सृचश्च मे चमसाश्च मे ग्रावानश्च मे स्वरवश्च म उपरवाश्च मे दिशवणे च मे द्रोणकलशश्च मे वायव्यानि च मे पूतभृच्च म आदावणीयश्च म आग्नेयद्रं च मे हविर्दानं च मे गृहाश्च मे सदश्च मे पुरोदाशाश्च मे पचताश्च मे ववृत्तश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मेऽश्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे शक्वरीरङ्गुलयो दिशश्च मे यज्ञेन कल्पन्तामृक् च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मर्तुश्च मे वृतं च मे होरात्रयोर्वृष्ट्या बृहद्रतन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रयविश्च मे त्रयवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे
त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे पष्टवाच्च मे पष्टौही च म उक्षा च मे वशा च म ऋषभश्च मे वेहच्च मे नद्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षत्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धा च व्यश्नियश्चान्द्यायनश्चान्त्यश्च बौवनश्च भुवनश्चाधिपतिश्च ॐ इदा देवहुर्मनुर्यज्ञनिर्बृहस्पतिरुक्तामदानि शगुंसि षद्विश्वे देवा सूक्तवाचा पृथिवीमाथर्मामा हिगुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्याम् मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरो नुमदन्तु ॐ शान्ति शान्ति शान्तिः समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शान्ति शान्ति शान्ति